कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थ्य देशिककटाक्षभिषक्प्रसादात् तत्रापि देवि लभते सुकृती कदाचित् अत्यन्तदुर्लभम् अपाङ्गमहौषधन्ते। कामाक्षि देशिककृपाङ्कुरमाश्रयन्तः नानातपो नियमनाशितपाशबन्धाः वासालयं तव कटाक्षम् अमुं महान्तः लब्ध्वा सुखं समधियः विचरन्ति लोके। साकूतसंलपितसम्भृतमुग्धहासं व्रीडानुरागसहचारि विलोकनन्ते कामाक्षि कामपरिपन्थिनि मारवीरसाम्राज्यविभ्रमदशां सफलीकरोति। कामाक्षि विभ्रमबलैकनिधिर्विधाय भ्रूवल्लिचापकुटिलीकृतिमेव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौळेः अङ्गार्धराज्यसुखलाभम् अपाङ्गवीरः। कामाङ्कुरैकनिलयः तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनाम्। कालाम्बुवाहनिवहैः।